श्रीसङ्कटनाशन विष्णुस्तोत्रम्। नारद उवाच पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः शवाशवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गहरियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः शवाशवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गहरियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः शवाशवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गहरियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः शवाशवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गहरियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः शवाशवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे
भुजङ्गहरियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरे पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः शवाशवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गहरियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरे पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः शवाशवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गहरियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरे पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः शवाशवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गहरियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरे पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः शवाशवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गहरियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरे पुनर्दैत्यं शमायान्तं
दृष्ट्वा देवाः शवाशवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्ख पद्मारिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गहरियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गे सतल्पे शयानाग्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः शवाशवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्ख पद्मारिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गहरियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गे सतल्पे शयानाग्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। इति श्री पद्मपुराणे पृथु नारद संवादे सङ्कष्टनाशनं नाम विष्णुस्तोत्रं सम्पूर्णम्। ओम श्री विष्णवे नमः।